এই যে আমার বেশি লোক তোর কিসে ଆକାଶ ତ ଭାଇ ଯାଇଛନ୍ତି ସେଥିରେ। ଆରେ 12 ଜଣ ଯାଇକି ସେଠି ଯୋଉ କାମ କରିକି ଆସିଲେ, ସେଠି କିଏ ବସ୍ତି କାଙ୍ଗାଳି ବାମୁଣ ଭଳିଆ ଲୋକ ଚାକିରି କରୁଛନ୍ତି। ବାମୁଣ କିଏ ବାଜା ବଜେଇ ଦେଇছে। ସତ୍ୟ ସତ୍ୟ ନେ କଇ କହିଲେ ନା। ଯା ସଲା ପଳାଅ, ଚ୍ୟାନେଲ ବସି ଛୁଆମାନେ ପଳାଅ, ଛୁଆମାନେ ପଳାଅ। ପାଗଳ ହେଇଗଲାଣି ଆମ ପଇତା, ପାଗଳ ହେଇଛି। ମୁଁ ଚାଲିଲି। ପଇସା ନେଇକି ପଇସା ନେଇକି। 9 10, 9 10 ଚିଠା କରିଦବ, আমার হিসাব বসে ଦେଇଛି। ହେଇଗଲା ମୋ ପାଣି ଦବ। ବଢିଆ କରି ଦେଇଛି, ତମକୁ ଲଗେଇଦେଲି। ପଡ଼ିବନି। ତମେ ତାଙ୍କ ଉପରେ ପକେଇବ ନା ତମେ ଉପରେ ସେମାନେ? ତମେ ତାଙ୍କ ପୁରୋହିତ। ବଡ ବ୍ରାହ୍ମଣ ଇଏ ନାଇଁ? ସବୁଠୁ ବଡ ବ୍ରାହ୍ମଣ ହଉଛନ୍ତି ଜୟମନ୍ଦିର, ସିଏ ନୁହେଁ ମୁଁ। ଭଗିନୀ 10 ହିସାବରେ। शान्तिरन्तरक्षको शान्तिराप शान्तिरोखदयः शान्तिर्विश्वेदेवा शान्तिः शान्तिरेधेयतो यतः समिहसे ततो न अभयं कर। शङ्नो गुरुः प्रजाभ्यः भयं नः पशुभ्यः। हरिः ओम्। ଶଙ୍କର ମୋରେ ବିହାରିଣୀ ବିମଳେ ମତି ରାସ୍ତା ତବ ପଦ କମଳେ, ମମତି ରାସ୍ତା ତବ ପଦ କମଳେ, ମମତି ରାସ୍ତା ତବ ପଦ କମଳେ। ଭାଗୀରଥି ସତ ଜଳ ମହିମା ଖ୍ୟାତ। ନାହଂ। तत्सवितोर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। इति ब्रह्माचार्य चन्दन तद् नमस्कारम्। ॐ अपवित्रोपवित्रो वां सर्वावस्थां गतोऽपि वां यस्मरेत् पुण्डरीकाक्ष्यं सवायभ्यां तरस्सुजिः पापोऽहं पापकर्माहं पापतमापापसम्भवाः हितं विरूपाक्ष्यं सर्वपापहर हरे सर्वक्लेश हर हरे। पितृ एकादशा संप्राप्त्य हरिहरार्चन कर्मणि वस्तुग्रहणे पूजन मातृपितृचरणकमलेभ्यो नमः। प्रधान देवता हरिहराय नमो नमो नमः। पुष्पाख्यतं गृहीत्वा लक्ष्मीनारायणाभ्यां चिन्तयेत्। ॐ तं देवलग्नं सुदिनं तदेव आरावलं चन्द्रवलं तदेव लक्ष्मी लक्ष्मी आसासुरासि भवदाङ्गवल्ले भासै पदासि कृतदुर्धसिन्धो मन्दास्मितरिणेन्दितसारदेन्दः वन्दे रविन्दासनसुन्दरे वन्दे रविन्दासनसुन्दरे त्वा वन्दे रविन्दासनसुन्दरे त्वा संसारदावा नरलीढलोका प्राणाय कारुण्यधनाधनात्वा भ्रातस्य कल्याणगुणास्य वन्दे गुरुश्री चरणारविन्दः वन्दे गुरुश्री चरणारविन्दं वन्दे गुरुश्री चरणारविन्दं। कपिलोकजगर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः चैतन्यावाने अपटे शृणुयादपि संग्रामे सङ्गणे शैव विविधस्य न जायते। यज्ञं कुरु मे देव सर्वकार्येषु सर्वदा। एकदन्ताय लम्बोदराय गजाननाय पार्वतीप्रियपुत्राय गं गणपतये नमो नमः। पुष्पाञ्जलि समर्पयामि नमः। इति परम् आचार्य आद्य दीपं पूजयेत्। अद्य दीपं पूजयेत्। हरि ओम अग्निर्ज्योतिषं त्वावायवदें प्राणावदें मातृकाभूताय भूर्भुवस्वदीपाग्नये नमो नमः। दीपाग्निमावाहयामि स्थापयामि ध्येयामि तर्पयामि श्रीपादुकं पूजयामि च नमस्कारं करोमि। भूर्भुवस्वदीपाग्नये आसनं नमः। पादासनं नमो नमः। पादपद्मं नमः। शैलस्य स्वाहा पञ्चामृतेन शुद्धोदकेन मार्जयामि। श्रीगन्धं नमः। पुष्पाणि बहुषडधूपस्वादीपस्वामुखेयात्मनियकं सदाः भिक्षणादि संस्कृत्य धर्मादि संस्कारं कृत्वा हस्ते जलजलकं गृहीत्वा नाभ्या आसिदन्तरिक्षकोशेष्णोद्योः समवर्ततम् पद्भ्यां भूमिर्दिशं श्रोत्रं तथा लोकान् अकल्पयन् कृष्णपदनामाग्नये चक्षुगोचरनानाविधं मृततुल्यनैवेद्यं स्वाहा नैवेद्यं दिव्राणादिपञ्चप्राणमुद्रामृतरसे प्राणाय पराय व्यानाय उदराय समनाय स्वाहा नैवेद्यं तपतिमुखेयाचमनीयकं सदाः हस्ते पूजाङ्गपुष्पं गृहीत्वा पूजादौ स्वजने खलु व्रतविधौ माङ्गल्यकृत्यस्तथा प्रज्वाल्यं समस्तकुशलां स्तम्भयमानं हरिः अत्राह्यो प्रतितिं बिभृजरूपां त्वं सर्वदा संग्रह। त्वं दीपं प्रणमाम वैहितक स्वामी जगन्नाथ स्वामी नयन पथे तुम्हे सदा उभा हस्ते वेणु शिरसि पुच्छ देहे शोभे पीत पार सुशांत नेत्र रे सहचर गणे হইছ দিব্য ইঙ্গিত। সুন্দরী গীত সদা কালে কালে উমাপতি তুম্ভ নাম। জগন্নাথ স্বামী तुम्हे सदा उग्रतारा सुलपाणि सुभद्रा भुवनेश्वरी जगन्नाथ सख्या दक्षिण कालिका नीलाचल निवासाय नित्याय परमात्मने। विष्णु नमोद्य पूर्वोक्तविशेषणाविशिष्टाय उच्चारण कर दिवा गोत्र नाम उच्चार्य गोत्र ଗୁଡ଼ ବାଜିବ ବାବା, ଗୁଡ଼ ବାଜିବ, ଗୁଡ଼ ବାଜିବ ଇଆଡ଼କୁ ଆ। କାମ ସତେ କାମ ଗାୟତ୍ରୀ ପଚିବ। एतद्दीपदेव्य श्री विष्णुवे नमः सम्प्रदानाय आशीर्वादित नाना गोत्रस्य ब्राह्मणाय नमः। राधाश्याम नाम ମାମି ଅଛି ନା ବେ ଏଟା ପଛକୁ କୁଟୁ କୁଟୁ ନା କାଇଁ ଆଗକୁ ଛାଡ଼, ଛାଡ଼ି ଦିଅ, ଆସୁନ, ଛାଡ଼ ପଛକୁ। ଆଉ କିଏ ଅଛି? ଆସୁନି। 10 ମିନିଟ୍ ଯାଉଛି। ଆଉ ଗୋଟେ ଡାକ ପାଦୁକା ଦିଅ, ପାଦୁକା ଦିଅ, ଜୁତାଟା ଦିଅ। এই ଜଗନ୍ନାଥ ପାନୁଡ଼ି ଭାଉଜ, ଭାଉଜ ଡାକ। ବସିଯାଉଛି। পানি কাটা আছে নাকি? ତାପରେ କିଏ ଧରିକି ତ କିଏ ବୁଲିବା ପାଇଁ କହୁନାହାନ୍ତି। ଆଣିବ। ସଂଗ୍ରହ ଯଜ୍ଞ ସାଧନ୍ତ ବିବାହ ସିନ୍ଧୁ ବର୍ଦ୍ଧନ ହସ୍ତେ ନ ଗଚ୍ଛନ୍ତୁ ଦେବତା ଗୁରୁ ବ୍ରାହ୍ମଣ। ରଘୁନାଥ ଦକ୍ଷିଣାଟା ମାଗିବ ନା ରେ? ରଘୁନାଥ ଦକ୍ଷିଣା, ଶିବଙ୍କ ଦକ୍ଷିଣା, ଅନୟା ଦକ୍ଷିଣା। ହ୍ୟାଲୋ, କାମ ସାଙ୍ଗି ରଖ ନିଅ। ଆସ ଆସ, ଶୀଘ୍ର ଆସ, ଶୀଘ୍ର ଶୀଘ୍ର ଆସ। ମୋ ଲାଇନ୍ କରି ଆଇଲା କାମ ସରିଯିବ। ଲାଲୁ ନେ, ନେ ଉପର ନିଅ, ପାଇବ। ହଁ ନେ, ହାତ ଦେଖା, ଖାଇଦେ। ଆଉ ଟିକେ ତା ମୁଣ୍ଡ ଦିଅ, ତାକୁ ଦେ, ଆଉ ଟିକେ ତା ମୁଣ୍ଡ ତାକୁ ଦେ, ଆଉ ଟିକେ ପଛରେ ଦେ, ଆଉ ଟିକେ ଦେ ତା ମୁଣ୍ଡକୁ ଦିଅ। ଆହୁରି ବସିଲା, ସବୁ ଛାଡ଼ ପକେଇଦେଲା। ମତେ ଟିକେ ଦବ ନା, ଏ ରଙ୍ଗ ରହିଲା। କାଇଁ ରଙ୍ଗ କାଇଁ? ରଙ୍ଗ ତ ନାହିଁ। ଏ ତପିନ ନା, ଏ ଦବ ନା, ସେ ଏ ରଙ୍ଗ ରହିଲା ହେଲା।